नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। इण्डिगो विमानसंस्थायाः 10% सेवां न्यूनीकर्तुं केन्द्रसर्वकारस्य आदेशः। व्योमयात्रासेवायाम् इण्डिगो संस्थायाः कर्तव्यभङ्गमाधारीकृत्य 10% सेवां न्यूनीकर्तुं केन्द्रव्योममन्त्रालयस्य आदेशः। संस्थायाः प्रतिनिधिसङ्घेन सह उपवेशनानन्तरं केन्द्रव्योमयानमन्त्रिणा श्री के राममोहन नायडुना निगदितम् एतत्। अस्मात् कारणात् शैत्यकालसेवायाम् इण्डिगो संस्थायाः 30-200 सेवाः निरस्यमानाः भविष्यन्ति। आहत्य वर्तमानेषु 300-200 प्रतिदिनसेवासु ह्यः 400 सेवाः निरस्ताः जाताः। दिल्ल्यामेव 15-100 सेवाः निरस्ताः। भारतसंरम्भकान् उल्पन्नान् च आगोलविपण्यां प्रस्तूय तेषां व्यवसायान् लाभान् च वर्धापयितुं केन्द्रसर्वकारेण आविष्कृतः नूतन इन्द् ऐप् इति नूतन आवेदनस्य उद्घाटनं नवंबर मासस्य 26 दिने NIRDC निरवहत्। देशीय व्यावसायिक अनुसंधान विकसन संघः अथवा NIRDC एतदर्थं भारत व्यवसायिनां कृते बहवः नूतन पद्धत्यः आविष्करोति। व्यवसाय रंगस्य नूतन प्रवणताः अवसराः अनुदिन विपणि प्रवणता निर्यात रंगस्य प्रोत्साहन पद्धत्यश्च च संघस्य प्रधान दौत्यं भवति। धन्यवादः।